श्रीमद् वाल्मीकि रामायणं बालकाण्डं द्वाविंशः सर्गः वसिष्ठोपदेशात् रामदाने दशरथस्योद्युक्तत्वं योद्युक्तत्वं स्वस्त्ययनपूर्वकं रामलक्ष्मणयोर्निष्क्रमणं विश्वामित्रा तयोर्बला अधिबलात् प्राप्तिश्च तथा वसिष्ठे ब्रुवति राजा दशरथ स्वयं प्रहृष्टवदनो रामं माजुहावस लक्ष्मणं कृतस्वस्त्यप्यनं मात्रा पित्रा दशरथेन च पुरोधसा वसिष्ठेन मङ्गलैरभिमन्त्रितं सपुत्रं मूद्युपाघ्राय राजा दशरथस्तदा ददौ कुशिकपुत्राय सुप्रीतेनान्तरात्मना ततो सुखस्पर्शो नीरजस्को ववौ तदा विश्वामित्रगतं रामं दृष्ट्वा राजीवलोचनं पुष्पवृष्टिर्महत्यासीत् देवदुन्दुभिः निःस्वनैः शङ्खदुन्दुनिर्घोषः प्रयाते तु महात्मनि विश्वामित्राय यावग्रे ततो रामो महायशाः काकपक्षधरो धन्वी तं च सौमित्रिरन्वगात् कलापिनौ धनुष्पाणि शोभयानौ दिशो दश विश्वामित्रं महात्मानं त्रिशीर्षाविव पन्नगौ अनुजग्मतुरक्षुद्रौ पितामहमिवाश्विनौ अनुयातौ श्रियाधीप्तौ शोभयन्तावनिन्दितौ तदा कुशिकपुत्रं तु धनुष्पाणि स्वलङ्कृतौ तदा कुशिकपुत्रं तु धनुष्पाणि स्वलङ्कृतौ भद्दगोदाङ्गुलीत्राणौ खड्गवन्तौ महाद्युती कुमारौ चारुवपुषौ भ्रातरौ रामलक्ष्मणौ कुमारौ चारुवपुषौ भ्रातरौ रामलक्ष्मणौ अनुयातौ श्रिया दीप्तौ शोभयेतामनिन्दितौ स्थानं देवमिवाचिन्त्यं कुमाराविव पावकी अद्यद्योजनं गत्वा सरैवा दक्षिणे तटे रामेति मधुरां वाणीं विश्वामित्रोऽभ्यभाषत गृहाणवत्ससलितं सलिलं सा भूत्कालस्य पर्ययः मन्त्रग्रामं गृहाणत्वं बलामतिबलां तथा न श्रमो न ज्वरो वाते न रूपस्य विपर्ययः न च सूक्तं प्रमत्तं वा दर्शयिष्यन्ति नैरृताः न बाह्वो सदृशो वीर्ये पृथिव्यामस्ति कश्चन त्रिषु लोकेषु वा राम न भवेत् सदृशस्तव बलामतिबलां चैव पटतस्तात राघव न सौभाग्येन दाक्षिण्ये न ज्ञाने बुद्धिनिश्चये नोत्तरे प्रतिवक्तव्ये समो लोके तवानघ एतद्विद्याद्वये लब्धे न भवेत् सदृशस्तव बला चाति बला चैव सर्वज्ञानस्य मातरौ तिपासेन ते राम भविष्येते नरोत्तम बलामतिबलां चैव पठतस्तात राघव गृहान सर्वलोकस्य गुप्तये रघुनन्दन विद्याद्वयमधीयाने यशश्चात भवेद्भुवि पितामहसुते ह्येति विद्ये तेजः समन्विते प्रदातुं तव काकुत् सदृशस्त्वं हि पार्थिव कामं बहुगुणा सर्वे
त्वय्येते नात्र संशयः तपसा संभृते चैते बहुरूपे भविष्यतः ततो रामो बलं स्पृष्ट्वा प्रहृष्टवदनशुचिः प्रतिजग्राहते विद्ये महर्षेर्भावितात्मनः विद्या समुदितो रामशुशुभे भीमविक्रमः सहस्ररश्मिर् भगवान् शरदीव दिवाकरः गुरुकार्याणि सर्वाणि नियुज्य कुशिकात्मजः ऊषुस्तां रजनीं तत्र सरैवां ससुखं त्रयः दशरथनृपसूनुसत्तमाभ्यां तृणशयनेनुचितेत तदोषिताभ्यां कुशिकसुतवचोनुलालिताभ्यां सुखमिव वासाविवसौ विभावरी च इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वाविंशः सर्गः।